तुलसी माता श्लोकम् यानमूले सर्वगीताने ज्ञानमध्ये सर्वदेवताः यदाग्रे सर्ववेदक्ष तुलसीत्वं नमामिहं शान्ति मन्त्रम् असतोमा सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतंगमय ओम शान्ति शान्ति शान्तिहि निद्रा श्लोकम् रामं स्कन्धं हनुमन्तं वयनतेयं रुकोदरणं शेनेह स्मरेन्नित्यं दुःस्वप्न स्तन्यनश्यति स्तन्यनश्यति नागस्तोत्रं नमस्ते देवदेवेश नमस्ते धरणीधर नमस्ते सर्वनागेन्द्र आदिशेष नमोऽस्तु कार्यप्रारम्भस्तोत्रम् शुक्लाम् वरदरम् विष्णुम् शशिवर्णम् चतुर्पुषम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये आपदनिवारणस्तोत्रम् आपदमपहार्तरम् दातरं सर्वसंपदां लोकाभिरामम् श्रीरामं भूयो भूयो नमाम्यहम्

सर्वदा, शान्ताकारं, शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिरुद्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्